प्रिय छात्राः, अद्य ईपीजी पाठशालायां भवतां भवतीनां च हार्दिकम् अभिनन्दनम्। मत्पक्षतः भवतां सर्वेषां कृते स्वागतं व्याहरामि। आदौ तावत् स्वकीयं संक्षिप्तपरिचयं दातुमुत्सहे। अहमस्मि अभिराजराजेन्द्रमिश्रः, प्राक् इलाहाबाद विश्वविद्यालये, हिमाचल प्रदेश विश्वविद्यालये शिमलानगरस्थे च मया प्राध्यापकरूपेण संस्कृतम् अध्यापितं। पश्चाच्च वाराणसीनगरे सम्पूर्णानंद संस्कृत विश्वविद्यालये कुलपतिपदं स्वीकृत्य देववाण्याः मया सेवा कृता। अद्य तावत् भवतां समक्षं संस्कृतस्य पद्यवाङ्मयम् अधिकृत्य मया किञ्चित् उच्यते। प्रथमं तावत् वेदविषये कथितं, तदनन्तरं पुराणविषये कथितं, तदनन्तरं चापि आर्षकाव्यम् अधिकृत्य मया व्याख्यानं प्रदत्तम्। एतदनन्तरम् इदानीं संस्कृतपद्यवाङ्मयम् अधिकृत्य भवतां कृते काचित् सामग्री मया प्रस्तूयते। भवन्तः सर्वे जानन्ति यत् संस्कृतरचनाधर्मितायाः कापि अनवच्छिन्ना परम्परा वेदयुगेभ्यः एव प्रवर्तते, या इदानीं यावत् जीवन्ती परिलक्ष्यते। प्रथमं वेदाः परिचयपदम् आनीताः, ततश्च पुराणानि विदितवेदितव्यानि कृतानि, ततश्चापि आर्षकाव्यद्वयं रामायणमहाभारतसंज्ञं सकलसंस्कृतवाङ्मयोपनिबद्धग्रन्थमणिमाल्य सुमेरुभूतं किञ्च उपजीव्यकल्पं मया व्याख्यातम्। इदानीं परवर्ती संस्कृतोपनिबद्धं त्रिविधं साहित्यं परिचीयते। त्रिविधं कस्मात्? पद्य गद्य नाट्यत्वात्। वस्तुतः रामायण महाभारतानन्तरमेव तत्प्रभावितस्य तन्निर्मितपथेन पुरस्कृतस्य वा साहित्यस्य रचना जाता। तत्साहित्यम् आसीत् त्रिविधं: गद्यं, पद्यं, नाट्यं च। अत्र काव्यशास्त्रदृष्ट्या किञ्चित् वक्तुम् आवश्यकं प्रतिभाति। वस्तुतः संस्कृतकाव्यशास्त्रस्य प्रारम्भो जातः भरतप्रणीतेन नाट्यशास्त्रेण। ख्रीस्तपूर्वचतुर्थशतके प्रणीतमिदं षट्त्रिंशकापरनामधेयं नाट्यशास्त्रं भरतप्रणीतं काव्यस्य दृश्यं श्रव्यं चेति उभयरूपं युगपदेव व्याख्याति। परन्तु भारतानन्तरमेव नाट्यशास्त्रात् काव्यशास्त्रं पृथग्भूतं। पृथग्भूतस्य तस्य काव्यशास्त्रस्य प्रथमावतरणं तु दृश्यते भामहप्रणीते काव्यालङ्कारे। तस्यामेव परम्परायां पश्चात् दण्डी काव्यादर्शम्, उद्भटः उद्भटालङ्कारं, मुकुलभट्टः अभिधावृत्तिमातृकां, आनन्दवर्धनः ध्वन्यालोकं, वामनः काव्यालङ्कारसूत्रवृत्तिं, रुद्रटः काव्यालङ्कारं, कुन्तकः वक्रोक्तिजीवितं, महिमभट्टः व्यक्तिविवेकं, मम्मटः काव्यप्रकाशं, राजशेखरः काव्यमीमांसां, रुय्यकः अलङ्कारसर्वस्वं, जयदेवः चन्द्रालोकं, विश्वनाथः साहित्यदर्पणं, पंडितराजो जगन्नाथश्च रसगंगाधरं प्रणीतवन्तः। काव्यशास्त्र प्रणयनस्य
सा परंपरा अद्यत्वेपि अक्षुण्णा वर्तते एव। भवतु भामहो दण्डी च सर्वप्रथमं काव्य विभाजनं कृतवन्तौ। भामहः भाषादृष्ट्या संस्कृतकाव्यं प्राकृतकाव्यम् अपभ्रंशकाव्यमिति विभाजनं करोति, परन्तु काव्यादर्शकारः आचार्य दण्डी काव्यं त्रिधा व्यवस्थापयति, गद्यं पद्यं च मिश्रं च त्रिधा काव्यं व्यवस्थितम् इति। परन्तु एते त्रयोऽपि भेदाः श्रव्यकाव्यस्यैव वर्तन्ते। दृश्यकाव्यं तु श्रव्यकाव्यात् सर्वथा पृथग्भूतम् एव वर्तते। साहित्यदर्पणकारः आचार्य विश्वनाथः सन्दर्भमिमं साङ्गोपाङ्गं व्याख्याति। तन्मतेन काव्यं सर्वप्रथमं भवति द्विप्रकारकं, दृश्यं श्रव्यं च। दृश्यकाव्यमेव अभिनेयम् अपि उच्यते, तदपि रूपकोपरूपकभेदाभ्यां व्यवस्थितं। ततश्च श्रव्यकाव्यं यद्भवति त्रिप्रकारकं, पद्यं गद्यं मिश्रं च। पद्यं चापि भवति मुक्तकं प्रबन्धात्मकं, प्रबन्धे च समायान्ति महाकाव्यानि खण्डकाव्यानि। गद्यमपि विभज्यते कथाख्यायिकाभेदाभ्यां, मिश्रं च भवति गद्यपद्य मिश्रणात्मकं चम्पूनामकम्। वेदपुराणार्षकाव्यानन्तरमेव महर्षि पाणिनि परिमार्जिता संस्कृत भाषा स्थिरा जाता लोके। भासकालिदासौ तस्याः एव संस्कृत भाषायाः आद्यौ कवि आस्ताम्। भासः केवलं दृश्यकाव्यान्येव प्रणिनाय तत्कृतानि 13 नाटकानि प्रसिद्धान्येव वर्तन्ते लोके, परन्तु कालिदासः दृश्यं श्रव्यं च इत्युभयमपि कृतार्थयान् चकार। अत्र तावत् सर्वप्रथमं संस्कृतस्य पद्यसाहित्यमेव विचार्यते। यद्यपि कालिदासात् पूर्ववर्ती किमपि काव्यं लघु दीर्घं वा नोपलभ्यते साकल्येन सम्प्रति, तथापि तत्पूर्वावधौ अपि काव्यकाराः संजाताः एव। अत्र न कापि विप्रतिपत्तिः। अष्टाध्यायीकारः महर्षिः पाणिनिरपि महान् काव्यकारः आसीत्। तत्प्रणीतस्य जाम्बवती विजयाख्य महाकाव्यस्य बहूनि स्फुटपद्यानि अवाप्यन्ते परवर्तिवाङ्मये। तेषां पद्यानां लालित्यमेव महाकाव्यस्य गौरवं माहात्म्यं च प्रकटयति। वर्षावर्णनपरं पद्यमिदं साहित्यसौन्दर्यदृष्ट्या कल्पनाचारुत्वदृष्ट्या च अवलोकनीयं प्रतिभाति। गतेर्धरात्रे परिमन्दमन्दं गर्जन्ति यत् प्रावृषिकालमेघाः, अपश्यति वत्समिवेन्दुबिम्बं तच्छर्वरी गौरिव हुंकरोति। चंद्रोदय वर्णन वैलक्षण्यम अपि तत्रैव तावत् जाम्बवती विजये महाकाव्ये द्रष्टव्यम्। उपोढरागेण विलोलतारकं तथा गृहीतं शशिना निशामुखं, यथा समस्तं तिमिरांशुकं तया पुरोऽपि रागाद्गलितं न लक्षितं। वात्स्यायन प्रणीते कामसूत्रे, महर्षि पतंजलि प्रणीते महाभाष्ये, रुद्रदाम्नः गिरनार शिलालेखे चापि दृश्यश्रव्य काव्य परंपरायाः संकेताः पुष्कलत्वेन प्राप्यन्ते। रुद्रदाम शिलालेखे तु स्फुट लघु मधुर चित्रकांत समयोदारालंकृत गद्य पद्यस्य उल्लेखः विस्मापयत्येव अस्मान्, यत् तस्मिन् कालेपि एतादृशं गद्यं पद्यं च लोके विद्यमानमासीत्। कामं तद्युगीनं काव्यम् इदानीं नोवाप्यते पुष्कलमात्रायां, तथापि तादृग्गुणविशिष्टस्य पद्यस्य तस्य अस्तित्वं तु आसीदेव इति मन्तव्यम्। ततः एव समायाति कालिदासस्य समयः, यो हि वर्तते एव अद्यापि मूर्धाभिषिक्तः संस्कृतकविः। तद्विषये सत्यमेव समीक्षितं केनापि सहृदयेन
पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव। कालिदास काव्यस्य इदमेव परम वैशिष्ट्यं यत् तद्विरचितं पद्यम् एकस्यापि अक्षरस्य परिवर्तनं न सहते। का कथा संपूर्ण पदस्य पदसमूहस्य वा। कालिदासः सुकुमार मार्गस्य कविः कथ्यते, संवेदनशीलस्य मार्गस्य कविः कथ्यते। कोऽयं सुकुमार मार्गः इति इदानीं विचार्यते। वस्तुतः समस्तमपि संस्कृत काव्यवाङ्मयं द्विधा विभक्तम् आचार्यैः, सुकुमार मार्गानुगतम् अलंकार मार्गानुगतं च। सुकुमार मार्गी काव्यं हृदय पक्षपोषकं संवेदना पोषकं च वर्तते, परंतु अलंकार मार्गी काव्यं शरीर पक्षपोषकं भाषा पक्षपोषकं कला पोषकं वा संदृश्यते। भामह युगात् प्राक् संस्कृत काव्य परंपरा सर्वतंत्र स्वतंत्रा आसीत्। काव्यं नासीत् काव्यशास्त्र नियम सीमितम्। काव्य रचनायाः आदर्शाः आसन् रामायण महाभारत पुराणकर्तारः। कवयो ये मानव संवेदनाम् एव मर्मानुभूतिमेव काव्य सर्वस्वं मन्यन्ते स्म, ते आसन् मर्त्यामर्त्य संस्कृति संयोजकाः, जड़ चेतन समन्वयकाश्च। अतएव प्राचीन कवितायां सर्वत्रापि मर्म संवेदनानाम् एव प्राचुर्यं समवलोक्यते। आदिकविः वाल्मीकिरपि एकमेव दृश्यम् अनेकाभिः उपमाभिः विशिनष्टि स्म। तद्यथा चंद्रोदयवर्णनमिदं पश्यन्तु। हंसो यथा राजतपंजरस्थः, सिंहो यथा मंदरकंदरस्थः, वीरो यथा गर्वितकुंजरस्थः, चंद्रोपि बभ्राज तथांबरस्थः। अशोकवनस्थां सीताम् अपि असौ प्रायेण 39 संख्यकाभिः उपमाभिः वर्णयति। एतादृशं वर्णनं परवर्ती वाङ्मये क्वचिदपि तावन्न दृश्यते। तद्यथा कपिः ददर्श वैदेहीं नावं सन्नामिवार्णवे इत्यादि दीर्घोऽयं प्रसंगः अस्मात् कारणात् अत्र परिहीयते। वाल्मीकेः वेदव्यासस्य चैव काव्यशैलीम् अवलम्ब्य कालिदासोऽपि स्वीयां काव्यसाधनां दृढयां चकार। यथा मयोक्तं यत् कालिदास काव्ये सर्वत्रापि शब्दपाकः परिलक्ष्यते। शब्दपाको नाम कवितायां शब्द परिवृत्य सहत्वं। तद्यथाह आचार्यो राजशेखरः यत्पदानि त्यजन्त्येव परिवृत्ति सहिष्णुतां तं शब्दन्यास निष्णाताः शब्दपाकं प्रचक्षते। परंतु राजशेखरस्य विदुषी पत्नी अवंती सुंदरी इदं शब्द परिवृत्य सहत्वम् अशक्तिं मन्यते, न तावत् पाकं। सा खलु रसोचित शब्द सूक्ति निबंधनमेव पाकं मन्यते। तन्मतं प्रस्तौति यथावत् आचार्यो राजशेखरः इयमशक्तिर्न पुनः पाकः इत्यवंती सुंदरी। यदेकस्मिन् वस्तुनि महाकवीनाम् अनेकोऽपि पाठः परिपाकवान् भवति, तस्मात् रसोचित शब्द सूक्ति निबंधनः पाकः। यदाह गुणालंकार रीत्युक्ति शब्दार्थ प्रथन क्रमः स्वदते सुधियां येन वाक्यपाकः समां प्रति तदुक्तं सति वक्तरि सत्यर्थे शब्दे सति रसे सति अस्ति तन्न विना येन परिस्रवति वाङ्मधु। भवतु नाम शब्द परिवृत्य सहत्वं भवेत् शब्दपाकः, रसोचित शब्द सूक्ति निबंधनं वा। उभयथापि महाकविः कालिदासः महीयते एव। तद्यथा यतो यतः षट्चरणोऽभिवर्तते ततस्ततः प्रेरितवामलोचना विवर्तितभ्रूरियमद्य शिक्ष्यते भयादकामापि हि दृष्टिविभ्रमम्। अत्र शाकुन्तलगते पद्ये
धीरोदात्त राजर्षेः व्यवहारं विडम्बयतः दुष्यन्तस्य कृते सर्वोचिततमः शब्दः प्रतीकभूतः षट्पदः एव परिलक्ष्यते शरीर संविधानक महिम्ना। षट्पदः सन् यह शरीर वैचित्र्यं धारयति तदाचरणं तु भविष्यत्येव विचित्रम् इति व्यङ्ग्यम् अत्र। अतएव विद्यमानेषु सत्स्वपि बहुषु भ्रमरपर्यायेषु षट्पद शब्दः एव अत्र रसोचितः प्रतीयते। एवं ही राजशेखर दृष्ट्यापि अवन्तिसुन्दरी दृष्ट्यापि अत्र शब्दपाकस्तु वर्तते एव। कालिदास समक्षं नासीत् किमपि नियामकं बन्धनकरं काव्यशास्त्रम्। अतएवासौ कृत्रिम धर्मान् उपेक्ष्य अनपेक्षित वर्णनानि उपेक्ष्य केवलं मर्मैव प्रकाशितवान् जीवनस्य। कथा प्रवाहानुरोधी केवलं काव्यशास्त्र रूढ़ि परम शास्त्र परिचयम अलंकारादि प्रयोगमपि असौ न प्रायशः कृतवान्। स्वभावोक्त्यैव कालिदासः उत्कृष्टतमं काव्यसौन्दर्यं जनयामास। शरपतन भयभीतस्य मृगस्य विलक्षणं चित्रं प्रस्तौति कविः स्वकीये अभिज्ञान शाकुन्तल नाम्नि विश्वप्रसिद्धे नाटके। पश्यन्तु तावत् ग्रीवाभङ्गाभिरामो मुहुरनुपतति स्यन्दने दत्तदृष्टिः पश्चार्धेन प्रविष्टः शरपतन भयात् भूयसा पूर्वकायं दर्भैरर्धावलीढैः श्रमविवृतमुखभ्रंशिभिः कीर्णवर्त्मा पश्योदग्रप्लुतत्वात् वियति बहुतरं स्तोकमुर्व्यां प्रयाति। कालिदासस्य तत्परंपरायाः अन्येषां कवीनां च काव्येषु भारतीय संस्कृतेः अद्भुतं चित्रणम् अवाप्यते। मानव मनोविश्लेषणं यथा यथं विधाय कालिदासः आत्मानं जनकविं घोषयति। सः खलु जीवनदर्शनम् उपस्थापयति येन पाठकस्य चित्तविश्रान्तिः जायते। मेघदूते यक्षः कथयति आत्मविषये नन्वात्मानं बहुविगणयन् आत्मनैवावलम्बे तत्कल्याणि त्वमपि नितरां मागमः कातरत्वं कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा नीचैर्गच्छत्युपरि च दशा चक्रनेमिक्रमेण। चक्रवत् परिवर्तन्ते दुःखानि सुखानि च इति यत् सुभाषितम् उपलभ्यते संस्कृत वाङ्मये तदेव सुभाषितम् अत्र प्रकारान्तरेण कालिदासेनापि तावत् स्वीकृतं वर्तते। इदमेव तावत् जीवनदर्शनं। जीवने न केवलं सुखं भवति न वा एकान्ततः दुःखं। सुख दुःखयोः निरन्तरमेव चक्रं प्रवर्तते एव। प्रायेण कवयः लघुकथानकं गृहीत्वा तस्य अनपेक्षितं प्रतननं कृतवन्तः। अनेनैव बुद्धिकौशलेन। तस्य बुद्धिकौशलस्य एकम् उदाहरणं तावत् पश्यन्तु। तद्यथा यावत्तोयधरा धरा धर धरा धारा धरा भूधरा यावच्चारु सुचारु चारु चमरं चामीकृतं चामरं यावद्रावण राम राम रमणं रामायणं श्रूयते तावद्भोग विभोग भोग भुवने भोगायते नित्यशः। एकम अन्यत पद्यम काव्य प्रकाशे तावत् उल्लिखितं वर्तते। कह कह कुत्र न घुर्घुरायित घुरी घोरो घुरेत् सूकरः कह कह कम कमलाकरं विकमलं कर्तुं करीनोद्यतः के कानि वनान्यरण्यमहिषा नोन्मूलयेयुर्यतः सिंही स्नेह विलास बद्ध वसति पंचाननो वर्तते। अत्र तावत् कह कह के कानि कानि इति एषां शब्दानां प्रयोगः किञ्चित् अभूतपूर्वमेव सौन्दर्यं तावत् जनयति व्याकरणमूलकम्। षष्ठशतकात् ख्रैस्तात् आरब्धा इयं काव्यपरम्परा 12 शतकं यावत् अपरिवर्तिता अतिष्ठत्। परन्तु सहसैव तस्याः परम्परायाः विरोधः समारब्धः।
वस्तुतः कविता लोकजीवनेन सर्वथा असंबद्धा जाता। अतएव कालिदासं प्रति किंच सुकुमार काव्य मार्गं प्रति लोकानुरोधः भूयोपि तावत् स्फारीभूतः। अतएव कालिदासाभिमत काव्यस्य पुनरावर्तनम् अनिवार्यं जातम्। महाकविर्मंखकः व्याहरत् तावत् सुस्पष्टम्। यातास्ते रससार संग्रह विधिं निष्पीड्य निष्पीड्य ये वाक् तत्त्वेक्षुलतां पुरा कतिपये तत्त्वस्पृशश्चक्रिरे जायन्तेऽद्य यथा यथं तु कवयः ये ह्यत्र सन्तन्वते सानुप्रास कठोर चित्रयमकश्लेषादि शल्कोच्चयम्। आचार्य मंखकः स्पष्टम् उक्तवान् यत् प्राचीनाः कवयः कीदृशाः आसन्, अधुनातनाः कवयः कीदृशाः वर्तन्ते। एवं हि आचार्य मंखकः स्पष्टं ब्रूते यत् प्राचीनाः कालिदासादयः कवयः रससार संग्रह विधिं सम्यक्तया जानन्ति स्म, परन्तु ये खलु अधुनातनाः अलङ्कार मार्गानुगामिनः कवयः वर्तन्ते ते तावत् सानुप्रास कठोर चित्रयमक श्लेषादि शल्कोच्चये एव कुशलाः वर्तन्ते। उभयोः तावत् महदन्तरं वर्तते। इयं समीक्षैव संस्कृतकवितायाः मार्गद्वयं सम्यक्तया समीक्षते। कालिदासः रघुवंशं कुमारसम्भवम्, अश्वघोषः बुद्धचरितं सौन्दरनन्दं, कुमारदासः जानकीहरणम्, अभिनन्दो रामचरितं च महाकाव्यं प्रणीतवान्। अलङ्कार मार्ग पोषकेषु कविषु भारविः किरातार्जुनीयं, माघः शिशुपालवधं, रत्नाकरः हरविजयं, शिवस्वामी कफिणाभ्युदयं, श्रीहर्षश्च नैषधीयचरितं, कविराजादयश्च द्वादश काव्यानि प्रणीतवन्तः। एषु सर्वेषु महाकाव्येषु चित्रात्मकतैव तावत् आद्यन्तं प्रभवति। परन्तु 12 शतके ख्रैस्ते एव कालिदास पुनरावर्तन परं यत् आन्दोलनं समुत्थं तस्य प्रायेण सर्वेपि पक्षधराः सुकुमार मार्गीय काव्यपरम्परायाः एव समर्थकाः आसन्। तेषु प्रमुखाः आसन् विक्रमाङ्कदेवचरितकारः बिल्हणः, नवसाहसाङ्कचरितकारः पद्मगुप्तपरिमलः, श्रीकण्ठचरितकारो मंखकः, शिवलीलार्णवकारो नीलकण्ठदीक्षितश्च। बिल्हणस्तेषां मूर्धन्यः आसीत्। व्यासदासापरनामा क्षेमेन्द्रोऽपि अस्याः एव धारायाः कविः आसीत्। परन्तु प्राचीना नवीना वा सर्वेपि संस्कृतकवयः महाकाव्यकाराः एव नासन्। अनेके तावत् मुक्तककाराः सुभाषितकाराश्चापि अभूवन्। परन्तु तेषां काव्येषु मानवजीवनमूल्यानां कापि अमन्दमन्दाकिनी धारा प्रवहन्ती दृश्यते। अस्याः कवितायाः अपि नैकविषयाः वर्तन्ते। इयं कविता नीति, श्रृंगार, वैराग्यान्यापदेश, देवस्तुतिपरका च वर्तते। परन्तु सर्वत्रापि अमन्दप्रवाहः शाश्वतसत्यानाम् अवलोक्यते। तत्र तावत् प्रमुखायते योगिराजो भर्तृहरिः। भर्तृहरेः प्रत्येकं पद्यं जीवनाधारक मंत्रकल्पं प्रतीयते। मनस्वितां परिभाषते कविः। क्वचिद् भूमौ शय्या, क्वचिदपि च पर्यङ्कशयनं, क्वचिच्छाकाहारः, क्वचिदपि च शाल्योदनरुचिः, क्वचित् कन्थाधारी, क्वचिदपि च दिव्याम्बरधरो मनस्वी कार्यार्थी, न गणयति दुःखं न च सुखं। विधेः प्रबलतां दृष्टान्तयति कविः। शशिदिवाकरयोर्ग्रहपीडनं, गजभुजङ्गमयोरपि वन्धनं, मतिमताञ्च विलोक्य दरिद्रतां, विधिरहो बलवानिति मे मतिः। कमपि
पुरुषार्थ विशेषम अभिलक्ष्य प्रणीतम सांगोपांगम काव्यम सर्गबद्धम महाकाव्यम अभिधीयते। कस्यचित् नायकस्य संपूर्ण जीवन चित्रणमपि भवति महाकाव्यम। तत्र कश्चित् देवो नरपतिर् महापुरुषो महीयसी नारी वा नायको भवति। श्रृंगारवीर करुणानाम एकः कोपि प्रधान रसो भवत्यत्र। महाकाव्यस्यैव खंड रूपम भवति खंडकाव्यम जीवनस्य आंशिकं चित्रणं। कस्यचित् पुरुषार्थस्य खंडवर्णनम्। इदमेव खंडकाव्यम पद्यानां शतसंख्यतया शतकाव्यम जायते। अन्यापदेशानां निबंधनतया अन्यापदेश काव्यम अन्योक्ति काव्यम वा भवति। देवस्तुति परकत्वात् तदेव स्तोत्र काव्यम कथ्यते। नीति प्रतिपादनात् नीति काव्यमपि समुच्यते। इदमेव तावत् यात्रा काव्यम लहरी काव्यम विमान काव्यम संदेश काव्यम दूत काव्यम चापि समुच्यते तत्तत् वैशिष्ट्यैः। तथापि अन्योक्ति काव्य नीति काव्य स्तोत्र काव्यानां स्थानं खंड काव्ये सर्वोपरि वर्तते। पंडित राजजगन्नाथ विरचिताः लहर्यः तस्य समर्पण भावस्य गांभीर्यं प्रकटयन्ति। गंगाम् उद्दिश्य कथयति कविः जडानन्दान् पंगून् प्रकृतिबधिरानुक्ति विकलान् ग्रहग्रस्तानस्ताखिल दुरित निस्तार सरणीन् निलिम्पैर्निर्मुक्तानपि च निर्यान्तर्निपतितान् नरानं बत्रातुं त्वमिह परमं भेषजमसि। अपि प्राज्यं राज्यं तृणवत् परित्यज्य सहसा विलोलद्वानीरं तव जननि तीरं शितवतां सुधातस्वादीयः सलिलमिदमातृप्ति पिबतां जनानामानन्दः परिहसति निर्वाण पदवीम्। अन्यापदेश काव्येषु कविः कमपि पशुं पक्षिणं जीवं वा संबोध्य व्यंग्यमुखेन कमपि चेतन जीवं संदिशति। उभयोः संविधानक साम्यवशात् संदेशोऽयं भवत्येव हृदयोद्बोधकरः। ये खलु स्वार्थ सिद्ध्यर्थं कमपि सेवन्ते ते पलायन्ते विपद्दिनेषु परन्तु परमार्थतः सेवमानास्तु सार्धम एव जीवन्ति सार्धम एव म्रियन्ते च। तस्मिन् विषये व्याहरति पंडितराजः अन्योक्ति मुखेन आपेदिरेम्बरपथं परितः पतंगाः भृंगाः रसालमुकुलानि समाश्रयन्ते संकोचमञ्चति सरस्त्वयि दीनदीनो मीनो नुहन्त कतमां गतिमभ्युपैतु। क्वचित्तु प्रगाढ़ संवेदना मात्रं व्यंग्यं परिलक्ष्यते यथा आदाय मांसमखिलं स्तनवर्जमंगात् मां मुञ्च वागुरिक याहि कुरु प्रसादम् अद्यापि घासकवलग्रसनानभिज्ञो मन्मार्गवीक्षण परस्तनयो मदीयः। पद्येऽस्मिन् केवलं मातृहृदय संवेदनैव प्रकटिता कविना व्याधनिहत हरिणी माध्यमेन। हरिणी तावदत्र प्रतीकमात्रभूता। वस्तुतः हरिणी माध्यमेन कस्याश्चित् मर्त्यकोटिकजनन्याः संवेदनशीलायाः संवेदना कविना प्रकाश्यते। पद्यानि यद्यपि श्रव्यकाव्यस्य अंगानि भवन्ति परन्तु पदैः चतुर्भिर्नियतत्वात् छन्दोबद्धं भवति पद्यं। गद्ये च छन्दोबद्धता न भवति। मिश्रकाव्ये चंपूपर्याये पद्यगद्ययोः मिश्रणं भवति। परन्तु पद्यस्य प्रयोगः न केवलं श्रव्यकाव्ये एव अपितु दृश्यकाव्येष्वपि नाटकादिषु अपि न वार्यते। किंच गद्यपरकेषु कथाख्यायिका ग्रंथेष्वपि क्वचित् पद्यप्रयोगः दृश्यते एव। प्रायेण रूप सौंदर्य वर्णन संदर्भेषु धीर गंभीर भाव प्रकाशनावसरेषु उद्दाम प्रकृति वर्णनेषु च कवयः पद्यम एव प्रयुञ्जन्ति। नायिका रूप वर्णनम
यथा अभिज्ञान शाकुंतले पद्येनैव तावत् क्रियते कालिदासेन। सरसिजमनुविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिकमनोज्ञा बल्कलेनापि तन्वी किमिव हि मधुराणां मंडनं नाकृतीनां। यथा वा गद्यात्मक कथा ग्रंथे पंचतंत्रेपि दैव योग बलीयस्त्वं निरूपयति रचनाकारः पद्य माध्यमेनैव। सहि गगन बिहारी काम संतापहारी दशशतकरधारी ज्योतिषां मध्यचारी विधुरपि विधियोगात् ग्रह्यते राहुणासौ लिखितमपि ललाटे प्रोज्झितुं कः समर्थः। प्रबंधापेक्षया मुक्तक पद्यानां संख्या बृहती परिलक्ष्यते। न सर्वे कवयः भवन्ति महाकाव्यकाराः, परन्तु संप्राप्ते सति वाणी कृपा भावे 10-5 पद्यानि तु प्रायेण सर्वे एव लिखन्ति। एतानि पूर्वापर संदर्भ विरहितानि पद्यान्येव मुक्तकानि उच्यन्ते। नवम शतकोत्पन्नः महाकविर्भल्लटो लिखति चंदने विषधरान् सहामहे वस्तु सुंदर मगुप्तिमत्कुतः रक्षितुं वद किमात्मगौरवं संचिता खदिरकंटकास्त्वया। विलक्षणमेव मुक्तकमिदं ये खलु वैभवं माहात्म्यं आभिजात्यं च विडम्बयन्ति कृत्रिमं जीवनं यापयन्ति तान् अभिलक्ष्य निरंकुशस्य कवेः मर्मोक्तिरियम्। एवं ही कालिदासात् इदानीं यावत् महाकाव्य खंड काव्य मुक्तक रूपैः स्वैः संस्कृत काव्यवाङ्मयं लोकम् अनुरञ्जयत् सार्थकतां भजते। प्रियाः छात्राः, श्रुतं भवद्भिः मदीयं व्याख्यानम्। अस्मिन् व्याख्याने मया संस्कृतस्य पद्यवाङ्मयम् अभिलक्ष्य स्वकीयाः विचाराः प्रकटिताः। भवन्तः सर्वे जानन्ति यत् मुख्यरूपेण संस्कृतसाहित्यं त्रिधा विभक्तं वर्तते। तत्र तावत् पद्यमेकं गद्यमपरं पद्यगद्ययोश्च मिश्रणं चम्पूनामकं तृतीयं वर्तते। तत्रापि अद्य अस्मिन् व्याख्याने केवलं पद्यवाङ्मयम् एव आदितः प्रारभ्य इदानीं यावत् विकसितं मया प्रस्तुतं वर्तते। इदं पद्यं प्रायेण द्विधा विभक्तं वर्तते, मुक्तकं प्रबन्धात्मकं च। यत् खलु प्रबन्धात्मकं पद्यं तस्मिन् पद्ये कापि कथा वर्ण्यते। कस्यापि नायकस्य जीवनकथायाः साकल्येन खण्डशः वा अनुवर्तनं भवति। यदि कस्यचित् नायकस्य सम्पूर्णमपि जीवनं साङ्गोपाङ्गं वर्ण्यते पद्यमाध्यमेन तर्हि सा रचना महाकाव्य नाम्नी भवति। यदि वा तस्य जीवनस्य आंशिकं चित्रणं वर्तते तदा तदेव तावत् खण्डकाव्यं भवति। खण्डकाव्यम् एव विविधैः नामभिः प्रस्तूयते। यदि खण्डकाव्ये पद्यानां संख्या शतप्राया भवति तर्हि तदेव भवति शतककाव्यं। यदि तत्र कस्यचित् देवस्य स्तुतिः क्रियते तर्हि भवति स्तोत्रकाव्यं। यदि अन्यापदेशाः तत्र संगृह्यन्ते तर्हि तदेव भवति अन्योक्तिकाव्यं। यदि दौत्यकर्म तत्र वर्ण्यते, संदेशवर्णनं वा तत्र विधीयते तर्हि तदेव काव्यं दूतकाव्यं संदेशकाव्यं वा भवति। अनेन प्रकारेण यद्यपि मूलसंज्ञा खण्डकाव्यम् इत्येव वर्तते, परन्तु तदेव खण्डकाव्यं स्वप्रतिपाद्य वैशिष्ट्यमहिम्ना विविधानि नामानि तावत् धारयति। अनेन प्रकारेण संस्कृतपद्यवाङ्मयम् अतीव पुष्कलं विशालं च वर्तते। संस्कृतवाङ्मये वर्तन्ते बहूनि महाकाव्यानि, बहूनि खण्डकाव्यानि, येषां परिगणनम् अपि तावत् सर्वथा अशक्यमेव प्रतीयते। परन्तु शैलीदृष्ट्या इदं पद्यं द्विविधं प्रतिभाति। एका शैली वर्तते सुकुमार शैली, अपरा वर्तते
अलंकार मार्गाशया शैली। सुकुमार शैल्याः कवितायां हृदय पक्षः एव तावत् महीयते, तत्र तावत् संवेदनानां चित्रणं भवति। कालिदासः अस्याः शैल्याः महान् कविः आसीत्, परन्तु संप्राप्ते सति षष्ठे शतके यदा सर्वं तावत् काव्य रचना संविधानकं काव्यशास्त्रेण अधिकृतं जातं, तदा काचित् कृत्रिम शैली प्रादुर्बभूव। सा शैली अलंकार मार्गः इत्युच्यते। सा शैली कलाम् आश्रयति। तस्याः शैल्याः यानि महाकाव्यानि वर्तन्ते, तेषु महाकाव्येषु तावत् संवेदनानां तादृशं पल्लवनं न वर्तते, यादृशं पल्लवनम् अलङ्काराणाम् अथवा चित्राणां चित्रालङ्काराणां यद्वा शास्त्रीय ज्ञानादिकानाम्। एवं ही संस्कृते बहुरूपता वर्तते महाकाव्यादिषु, परन्तु संस्कृत कवितायाः यत् अमृततत्त्वं वर्तते तत् अमृततत्त्वं तस्य मुक्तकेषु वर्तते। तानि मुक्तकानि लक्ष्यसङ्ख्याकानि, तानि मुक्तकानि विविधेषु संकलनग्रन्थेषु तावत् समये समये तैः तैः कविभिः संकलितानि वर्तन्ते। तेषु मुक्तकेषु जीवनस्य विविधानि चित्राणि वर्तन्ते। मानवजीवन सम्बन्धानाम् अनुभूतीनां बहूनि चित्राणि तत्र वर्तन्ते। तेनैव काव्येन संस्कृतसाहित्यम् इदानीमपि महीयते। संस्कृतकवितायाः यत् जनवादिरूपं वर्तते, तत् जनवादिरूपं तेषु महाकाव्येषु तावत् अवलोक्यते, न तावत् कथाबद्धेषु महाकाव्यादिषु। एवं ही संस्कृतस्य पद्यकाव्यं निश्चप्रचं विश्वस्य अन्येषां काव्यानां सन्तुलनायां महीयते एव इत्युक्त्वाहं विरमामि। भवद्भिः सर्वैः सप्रणयं मदीयं व्याख्यानमिदं श्रुतं, तर्हि भवतां समेषां कृते मत्पक्षतः वर्तन्ते एव धन्यवादाः।